श्रीगुरुभ्यो नमः। ॐ श्रीगुरुभ्यो नमः। ॐ श्रीगुरुभ्यो नमः। शरीरं सुरूपं तथा वा कलत्रं यशश्चारुचित्तं धनं मेरुतुल्यम्। मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम्। कलत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धवा सर्वमेतद्धि मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम्। षडङ्गादिवेदो मुखे शास्त्रविद्या कवित्वादिगद्यं सुपद्यं करोति। मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम्। विदेशेषु मान्यः स्वदेशेषु धन्यः सदाचारवृत्तेषु मत्तो न चान्यः। मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम्। यशो मे गतं दिक्षु दानप्रताप जगद्वस्तु सर्वं करे यत् प्रसादात्। मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम्। न भोगेन योगेन वा वाजिराजौ न कान्तामुखेनैव वित्तेषु चित्तम्। मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम्। अरण्येन वासस्य गेहेन कार्ये न देहे मनोवर्तते ते त्वनर्घ्ये। मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम्। गुरोरष्टकं यः पठेत् पुण्यदेहि यतिर्भूपतिर्ब्रह्मचारी च गेहि। लभेद्वाञ्छितार्थं पदं ब्रह्मसंज्ञं गुरोरुक्तवाक्ये मनो यस्य लग्नं। गुरोरुक्तवाक्ये मनो यस्य लग्नं। गुरोरुक्तवाक्ये मनो यस्य लग्नम्। इति श्री शङ्कराचार्य विरचित गुरु अष्टकं सम्पूर्णम्। ॐ श्रीगुरुभ्यो नमः। ॐ श्रीगुरुभ्यो नमः। ॐ श्रीगुरुभ्यो नमः।